देवीनारायणीयं दशकं 37 विष्णुमहत्त्वम्। पुरा हरिस्त्वां किल सात्विकेन प्रसादयामासमखेन देवी सुरेषु तं श्रेष्ठतमं चकर्त स तेन सर्वत्र बभूव पूज्यः। अधर्मवृद्धिश्च यदा त्रिलोके धर्मक्षयश्चापि तदा भवत्या धर्मं समुद्धर्तुम् अधर्मवृद्धं मार्ष्टुं च देव्येष नियुज्यते हि। स ईड्यते सर्वत एव सर्वैः पत्न्या च भूतैश्च समं गिरीशः इलावृते पुरुषसन्निधाने सङ्कर्षणाख्यं भजते मुरारिम्। तमेव भद्रश्रवसो हयास्यं भद्राश्ववर्षे मुनयस्तुवन्ति प्रह्लाद उच्चैर्हरिवर्षवासी विश्वार्तिशान्त्यै न हरिं च नौति। श्रीकेतुमाले खलु कामरूपं तं रम्यकी मत्स्यतनुं मनुश्च हिरण्मये कूर्मशरीरभाजं स्तुवन्ति नारायणमर्यमा च। महावराहं कुरुषूत्तरेषु भूराघवं किं पुरुषे हनुमान् तं नारदो भारतवर्षवर्ती नरं च नारायणमाश्रयन्ते। सत्कर्म भूमेर्भरतस्य राज्यं सन्त्यत्र वैकुण्ठकतैकसक्ताः तीर्थानि पुण्याश्रमपर्वताश्च जन्मात्रदेवा स्पृहयन्त्यजस्रम्। प्रह्लादपौत्र सुतलादिवासः सुरक्षितश्चात्मनिवेदनेन वार्धक्यरोगक्लमभीतिमुक्तो महाबलिर्वामनमेव नौति। सहर्षशीर्ष शिरसा ददक्ष्मां हलिहरेस्तामसमूर्तिरार्यैः संस्तूयमान सहनागकन्यः पातालमूले च सलीलमास्ते। विचित्ररूपं जगतां हिताय सर्वे स्तुवन्त्यच्युतमिद्धभक्त्या एनं कुरु त्वं वरदानदक्षं मातः कृपार्द्रे वरदे नमस्ते। श्रीमात्रे नमः।